श्री गणेश स्तोत्रम महागणपतीशूर मजेतं ज्ञानवर्धनम् एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्रक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम् अम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम् अनर्चितो विघ्नकर सर्वकार्येषु यो नृणां तन्नमामि गणाध्यक्षं भीममुग्रमुमासुतं मदमत्तं विरूपाक्षं भक्तिविघ्ननिवारकं सूर्यकोटिप्रतिकाशं भिन्नाञ्जनसमप्रभम् बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं नमोस्तु गजवक्त्राय गणानां पतये नमः मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेस्तु नमस्ते ब्रह्मचारिणे भक्तस्तुताय देवाय नमस्तुभ्यं विनायक त्वया पुराण पूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिता सर्वदानवः ऋषीणां देवतानां च नायकत्वं प्रकाशितम् यतस्ततः सुरैरग्रे पूज्यसेतं भवात्मज त्वमाराध्य गणाध्यक्षं सर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिवि रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चयेन् जपेत् त्रिकालमेककालं वा पूजयन्नियताशन राजानं राजपुत्रं वा राजमन्त्रेणमेव वा राज्यं च सर्वविघ्नेश वशं कुर्यात् स्वराष्ट्रकम् अविघ्नं तपसो मह्यं कुरु नौमि विनायक मयित्थं संस्तुतो भक्त्या पूजितश्च विशेषतः यत्फलं सर्वतीर्थेषु सर्वयत्नेषु यत्फलं तत्फलं पूर्णमाप्नोति स्तुत्वा देवं विनायकम्।